we move on to our next session. Vidwan Sri Dr. Karthik Sharma ji will be speaking on, will be delivering a Samskrita lecture on Bhashyarka Prakasha's arguments regarding the beginning of Gita Shastra. And after the Sanskrit lecture, he will be summarizing his talk in English as well. Just a brief introduction. Dr. Karthik Sharma ji is currently working as assistant professor in Chinmay Vishwavidyapeeth, situated in Kochi, Kerala. He completed his graduation and post-graduation in Advaita Vedanta from Madras Sanskrit College, Mylapore. And he has completed his traditional studies in Advaita Vedanta under Dr. K.S. Maheshwaran ji, whose lecture we had in the morning. And he has completed all the 15 levels of exam in the Mahapariksha in Advaita Vedanta from Tenali. He has also learned Tarka Sangraha in traditional manner from Dr. K.E. Devanathan ji. He has also studied advanced Vedanta texts under Mahamahopadhyaya Dr. Mani Dravid Shastrigal. And he has regularly participated in various Vakyartha Sadhas, seminars and conferences. He was honored with golden ring, that is Suvarnanguliyakam, by Mahasannidhanam Sri Bharati Tirtha Swamigal of Sringeri Peetham in 2019. He was also awarded with Advaita Vedanta Ratnam by Kanchi Kamakoti Peetham in 2019, and he was awarded by Indic Academy as well with the title Advaita Vedanta Vidwan Mani. And so we are very glad to have you, Karthik ji, on our program. Please go ahead and start your session. Gurur Brahma, Gurur Vishnu, Gurur Devo Maheshwara, Guru Sakshat Param Brahma Tasmai Shri Gurave Namah. Shri Gurubhyo Namah. Maya Gita Shastrasya Arambhaha Advaita Sampradayānusareణ Kutra Asti Iti Yat Nirupanam Ramaraya Kavina Samarthitam पूर्वपक्षोपस्थापन पूर्वकं यत् समर्थितं भाष्यार्थ प्रकाशे तद् यथामति यथा समयं तं विचारमत्र अहम् उपस्थापयिष्यामि। अद्वैत संप्रदाये भगवद्गीता शास्त्रं द्वितीयाध्याये 11 श्लोकादारभ्य अस्ति इति स्वीकृतमस्ति। तत्र यद्यपि 18 अध्यायः भगवद्गीतायाः 18 अध्यायः वर्तन्ते, 18 अध्यायः अपि भगवद्गीता इति शब्देन यद्यपि प्रसिद्धाः महाभारतान्तर्गताः एते अध्यायाः, तादृशप्रसिद्धिरस्ति चेदपि तत्र केनचित् कारणेन वक्ष्यमाणेन कारणेन प्रथमाध्यायस्य एवमेव द्वितीयाध्यायस्य 10 श्लोकाः ये वर्तन्ते तावत्पर्यन्तं गीताशास्त्रं न आरब्धं, किन्तु 11 श्लोकश्च अशोच्यान् अन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासून् अगतासूंश्च नानुशोचन्ति पण्डिताः इति 11 श्लोकः। अस्मिन्नेव श्लोके गीताशास्त्रस्य आरम्भः। तदुत्तरं 18 अध्याये सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति एतावत्पर्यन्तं भगवद्गीताशास्त्रम् इति तत्र शास्त्रस्य उपसंहारः इत्येवम् एतावन्तः ये श्लोकाः एतावान् यः भागः अस्यैव भागस्य गीताशास्त्रत्वमस्ति इति तु स्वीकृतमस्ति। परन्तु तस्य कारणं तु समर्थनावसरे मया उच्यते। अत एव भगवत्पादैः अपि प्रथमाध्यायस्य भाष्यं नैव विरचितं भगवद्गीतायाः, द्वितीयाध्यायस्य 10 श्लोकानामपि भाष्यं न विरचितं, किन्तु 11 श्लोकमारभ्यैव पूज्यपादैः भाष्यं विरचितमस्ति इत्यपि अत्र स्मर्तुं शक्यते। परन्तु अत्र विशिष्टाद्वैताचार्यैः, रामानुजाचार्यैः एवम् अन्यैश्च व्याख्याकर्तृभिः, भगवद्गीता व्याख्याकर्तृभिः एवं पक्षः स्वीकृतः अस्ति। अशोच्यान् अन्वशोचस्त्वम् इति यः भागः अस्ति सः भागः अपि इदानीं शास्त्रान्तर्गतः भवितुं नार्हति,
किन्तु तदुत्तरं विद्यमानः श्लोकः एव तदुत्तरश्लोकादेव शास्त्रारम्भः अस्ति इति तेषां मतं वर्तते। तं पक्षम् आदौ अनूद्य तत् खण्डनावसरे सिद्धान्तिनः आशयः सर्वांशेन मया विव्रियते। तत्रापि भाष्यार्कप्रकाशानुसारेण विव्रियते। अत्र सामान्यतः प्रसङ्गस्तु सर्वैः ज्ञायते एव, तथापि अत्यन्तं संक्षेपेण इदं कथयामि। अत्र महता संरम्भेण युद्धं कर्तुम् आगतः अस्ति अर्जुनः। युद्धभूमौ आगतोऽपि अर्जुनः तस्य भ्रमवशात् शोकवशात् तस्य इदानीं युद्धे प्रवृत्तिः न सञ्जायते। तथा च अर्जुनस्य क्षत्रियस्य सतः युद्धं तु धर्मः, तथा च युद्धे प्रवृत्तिः कारणीया इत्येतदर्थं भगवान् तत्र शास्त्रम् उपदेष्टुम् आरब्धवान्। तस्य शोकं भ्रमं च निवर्तयितुम् उपदेशं कर्तुम् आरब्धवान्। अशोच्यान् अन्वशोचस्त्वम् इत्यारभ्य। तथा च अत्र अस्मिन् प्रसङ्गे अशोच्यान् अन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे इति श्लोकः भगवता उपदिष्टः चेदपि अयं श्लोकः न शास्त्रान्तर्गतः इति तु रामानुजमतं विशिष्टाद्वैतमतं वर्तते। तत्र कुतः इति प्रश्ने सति अस्य वाक्यस्य न उपदेशपरत्वमस्ति, यतोहि अत्र किञ्चित् न उपदिश्यते। अस्य श्लोकस्य कुत्र तात्पर्यम् इति चेत् उपदेशः अग्रिमश्लोके आरभ्यते। न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमुतः परम् इति आत्मनित्यत्वादिबोधनेन उपदेशः आरभ्यते। अस्मिन् श्लोके तु केवलं शास्त्रस्य अवतरणमात्रम्। शास्त्रम् अवतारयितुम् अर्जुनस्य अत्र अवधानम् अपेक्षितम्। अवधानार्थं च अत्र भगवान् अत्र परिहासं करोति इति एतावन्मात्रम्। तथा च अत्र करिष्यमाणः यः शास्त्रोपदेशः तदर्थम् अपेक्षितं यद् अवधानं, तादृश अवधानम् अर्जुनस्य सम्पादयितुं भगवान् अत्र अर्जुनस्य परिहासं करोति इति एतदर्थम् अस्य श्लोकस्य आरम्भः अस्ति इत्येतत् तेषां मतं वर्तते। तथा च ते कथम् अत्र योजयन्ति, अत्र इदं कथं ज्ञायते इति चेत् तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः इति दशमश्लोकः वर्तते। तर्हि अत्र तमुवाच हृषीकेशः प्रहसन्निव भारत इति वर्तते। तर्हि प्रहसन्निव इत्यस्य परिहासं कुर्वन् इव इत्यर्थः। तर्हि अवश्यं भगवान् परिहासं करोति अर्जुनस्य इति वक्तव्यम्। अस्तु, तर्हि परिहासः कुत्र क्रियते? अग्रिमश्लोके क्रियते। अशोच्यान् अन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे इति। त्वं तु पंडित इव भाषसे, यः वस्तुतः नैव शोच्यः तत्रापि त्वं शोकं करोषि। पंडितः यथा भाषणं कुर्यात् तथा त्वं भाषसे, वस्तुतस्तु नैव पंडितः। पंडितश्चेत् गतासून् अगतासूंश्च नैव अनुशोचन्ति। मम अयं बन्धुः मरिष्यति इत्यादि कथनपुरस्सरं पंडितः नैव अत्र शोकं प्राप्नुयात्। परन्तु त्वं तु त्वया तु शोकः प्राप्यते इति कृत्वा अवश्यं त्वं तु न पंडितः, परन्तु पंडित इव भाषसे त्वम् इति कृत्वा अत्र परिहासः अवश्यं प्रतीयते। तथा च केवलम् अत्र परिहासः एव क्रियते इति वक्तुम् अत्र प्रहसन्निव इति वाक्यं तात्पर्यगमकमस्ति। यस्मात् प्रहसन्निव इति वर्तते तस्मादेव तदुत्तरश्लोकः परिहासार्थमागतः इति तु स्थितिः। तथा च इदं परिहासवाक्यम्। अस्तु, तर्हि उपदेशस्तु अग्रिमश्लोके आत्मनः नित्यत्वं बोधयति। न त्वेवाहं जातुनासम् इत्यादि। परन्तु एतदुपरि एकः प्रश्नः भवितुमर्हति। यदि एवं स्यात् तर्हि अत्र कश्चन क्लेशः अस्ति। अत्र तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तम् इदं वचः इति वाक्यं वर्तते। तर्हि इदं वचः उवाच इति इदं शब्दः वर्तते। इदं शब्देन तु तर्हि किं परामर्श्यते इति वक्तव्यम्। यतोहि इदं शब्दस्तु इदानीम् उपदेशपरश्लोकपरः इति वक्तव्यम्। परन्तु अग्रिमश्लोके तु अशोच्यान्वशोचस्त्वम् इत्यत्र तु इदानीं शास्त्रं नैव आरभ्यते। तथा च इदं शब्दस्य अर्थः अनुपपन्नः स्यात् खलु इति पृष्टे अत्र
अत्र आचार्यैः इदमपि विशिष्टाद्वैत आचार्यैः व्याख्याकर्तृभिः इदमपि स्वीकर्तव्यं भवति। अत्र इदं शब्दः यः वर्तते दशमश्लोके विद्यमानः, सः श्लोकः न 11 श्लोकं न परामर्शति, किन्तु तदुत्तर 12 श्लोकं परामर्शति। तथा च इदं वचः विषीदन् प्रहसन्निव इदं वचः किं वचः उवाच 12 श्लोकम् उवाच, ततः आरभ्य उवाच न त्वेव अहं जातुनासम् इति। तर्हि 11 श्लोकः स तु परिहासार्थः। तर्हि 11 श्लोकेन अवधानार्थम् अत्र परिहासं कृत्वा न त्वेव अहं जातुनासम् इत्यनेन शास्त्रोपदेशः आरब्धः इत्येवं ते योजयन्ति इति पूर्वपक्षः इति तेषां पक्षः वर्तते। एवं अत्र पूर्वपक्षे स्थिते अत्र इदानीम् अस्माकं सिद्धान्तः अत्र उद्घाट्यते। तथा न अत्र अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पण्डिताः इति अस्य गीताश्लोकस्यापि अवश्यं शास्त्रत्वं वक्तव्यमेव इति स्थितिः। कुतः हितशासन इति वक्तव्यम्। यत् हितम् उपदिशति तत् शास्त्रम् इति प्रसिद्धम्। तथा च प्रकृते अशोच्यानन्वशोचस्त्वम् इत्ययं श्लोकोऽपि हितम् उपदिशति इति कृत्वा इदं शास्त्रम् इत्येव वर्तते। अस्तु, तर्हि किं तत् हितम् उपदिशति इति चेत् अस्मिन् श्लोके शास्त्रस्य प्रयोजनं यः मोक्षः, यः शोकनिवृत्तिरूपपदार्थः वर्तते मोक्षः, सः मोक्षः अत्र प्रतिपाद्यते इति कृत्वा अवश्यं शास्त्र अभिमत प्रयोजन प्रतिपादकत्वात् प्रयोजनरूपं मोक्षरूपं यत् प्रयोजनं तदुपदिशति इति कृत्वा इदम् अवश्यं शास्त्रं भवितुम्। अस्तु, तत् कुत्र उपदिष्टम् इति चेत् नानुशोचन्ति पण्डिताः इति वर्तते। तर्हि न अनुशोचन्ति, शोको नाम कः? शोकः नाम दुःखं। तर्हि तथा च सर्वदुःखं सांसारिकं यत् सर्वं दुःखम् इदानीं शोकशब्देन अत्र विवक्ष्यते। न अनुशोचन्ति इत्युक्ते शोकनिवृत्तिः बोध्यते। तथा च सर्वदुःखनिवृत्तिः स एव मोक्षः। तच्च अज्ञानस्यापि उपलक्षणं, यतोहि दुःखमपि अज्ञानवशादेव भवति, तथा च अज्ञानस्यापि तद् उपलक्षणमस्ति इति कृत्वा अन्ततो गत्वा तत् अज्ञाननिवृत्तौ पर्यवस्यते इति कृत्वा अत्र अज्ञाननिवृत्तिः अथवा शोकनिवृत्तिरूपः यः मोक्षः सः अत्र प्रतिपाद्यते। न तावन्मात्रं वस्तुतः न मोक्षः केवलः न प्रतिपाद्यते, किन्तु मोक्षकारणीभूतं यत् ज्ञानं तदपि अत्र प्रतिपाद्यते। तत् कथम् इति चेत् नानुशोचन्ति पण्डिताः इति वर्तते शेषः। तर्हि पण्डिताः शोकं न कुर्वन्ति इति अर्थः प्रतीयते। पण्डिताः नाम यस्य पाण्डित्यं वर्तते, पण्डा यस्य वर्तते सः पण्डितः। पण्डा नाम आत्मज्ञानं। प्रकरणानुसारेण खलु प्रकृते ज्ञानं नाम किम् इति वक्तव्यम्। ज्ञानस्य सविषयकस्य प्रकरणानुसारेण आत्मविषयकज्ञानम् इत्येव वक्तव्यम्। तथा च पाण्डित्यम् आत्मविषयकज्ञानं। तथा च यस्य आत्मविषयकज्ञानं वर्तते सः शोकं न कुर्वन्ति इति अर्थः प्रतीयते। तथा च पण्डितोद्देशेन यः पाण्डित्यवान् वर्तते तदुद्देशेन शोकनिवृत्तिः विधीयते इति अत्र प्रतीयते। एवं कश्चन नियमः अत्र वर्तते। असति बाधके उद्देश्यतावच्छेदक विधेययोः कार्यकारणभावः इति कश्चन नियमः। अयं नियमः कुत्र सिद्धः इति चेत् धनवान् सुखी इत्यादि स्थलेषु सिद्धः अस्ति। यः धनवान् सः सुखी इति यदा उच्यते तदानीं धनवन्तम् उद्दिश्य सुखं विधीयते। तथा च विधीयमानं सुखम् उद्दिश्य तत्र धनं कारणम् इति अस्माद्वाक्यात् यथा प्रतीयते तद्वत् अत्र पण्डितोद्देशेन शोकनिवृत्तिः यदि विधीयते तर्हि उद्देश्यतावच्छेदकीभूतं यत् पाण्डित्यं ज्ञानं तत् ज्ञानं शोकनिवृत्तिं प्रति कारणम् इत्यवगम्यते। तथा च ज्ञानस्य अज्ञाननिवृत्तेश्च परस्परं कार्यकारणभावः अत्र अवगम्यते। तथा च मोक्षस्य आत्मज्ञानस्य च परस्परं कार्यकारणभावः अप्यत्र बोध्यते। तथा च हिततमो यः मोक्षः तादृशस्य हिततमस्य मोक्षस्य साधनं यत् ब्रह्मज्ञानम् उभयोः अस्मिन् श्लोके प्रतिपाद्यमानत्वात् अस्य श्लोकस्य हितोपदेशत्वं वर्तते इति कृत्वा अस्य श्लोकस्य शास्त्रत्वं नैव वारयितुं शक्यते इति कृत्वा अस्य श्लोकस्य शास्त्रत्वम् इति अस्य श्लोकस्य शास्त्रत्वम् अङ्गीकर्तव्यमेव इति पक्षः उक्तः। इयम् एका युक्तिः। एतदुपरि अन्या युक्तिः उच्यते।
तावन् अत्र भवता यदि रामानुजीय पक्षानुसारेण विशिष्टाद्वैतपक्षानुसारेण यदि 12 श्लोके एव इदानीं यदि शास्त्रम् आरभ्यते इति स्वीक्रियते तर्हि किं भविष्यति? कस्यचित् उत्सर्गनियमस्य सर्वसिद्धस्य परित्यागः कर्तव्यो भवति। कः उत्सर्गनियमः इति चेत् सर्वनाम यद्वर्तते तत् सर्वनाम अव्यवहितं शब्दतः प्रधानं पूर्वप्रकृतं योग्यं परामर्शति इति कश्चन उत्सर्गनियमः वर्तते। अव्यवहितप्रधानं पूर्वप्रकृतं योग्यं च परामर्शति। परन्तु एतादृशः यः नियमः अस्य नियमस्य पूर्वप्रकृतत्वांशे तु मया अपि त्यागः कर्तव्यः, भवता अपि त्यागः कर्तव्यः। यतोहि अत्र इदं शब्दः यद्वर्तते तत् इतः परं प्रकरिष्यमाणमेव परामर्शति इति स्थितिः। परन्तु प्रकरिष्यमाणमपि यदि परामर्शेत् पूर्वप्रकृतत्वांशे सङ्कोचः कर्तव्यश्चेदपि तत्र इदानीं भवता तत्र किं कर्तव्यं भवति? अव्यवहितत्वांशेऽपि भवता सङ्कोचः कर्तव्यो भवति, मया तु तन्न कर्तव्यं भवति। यतोहि अत्र किं वर्तते? इदं शब्दस्तु दशमश्लोके वर्तते। अत्र भवतां पक्षानुसारेण शास्त्रारम्भस्तु 12 श्लोके वर्तते। तथा च इदं दशमश्लोके विद्यमानेन इदं शब्देन 12 श्लोकः परामर्ष्टव्यः अस्ति, न तु मध्ये विद्यमानः 11 श्लोकः इति कृत्वा तत्र अव्यवहितः यः 11 श्लोकः यद्वर्तते वाक्यं तदेव इदं शब्देन परामर्ष्टुं शक्यते इति स्वीकारे तत्र अव्यवहितत्वांशः यः वर्तते सः संरक्षितो भवति। परन्तु तत् परित्यज्य तत्र 12 श्लोकपरामर्शकत्वं भवता स्वीक्रियते इति कृत्वा अत्र अव्यवहितत्वांशेऽपि भवता परित्यागः कर्तव्यः इत्ययम् एकः दोषः भवतः वर्तते। मम पक्षे तु सः दोषः नास्ति इति एकः दोषः। अपरः कः दोषः अस्ति इति चेत् अत्र भवतः अयम् अभिप्रायः वर्तते तत्र 11 श्लोकः परिहासपरः इति। परन्तु तथा परिहासपरत्वं तस्य वाक्यस्य कदा स्यात्? यदि प्रहसन्निव इत्यनेन अंशेन तस्य अन्वयः यदि स्यात्, दशमश्लोके विद्यमानेन प्रहसन्निव इत्यनेन अंशेन 11 श्लोकस्य यदि अन्वयः स्यात् तर्हि 11 श्लोकस्य परिहासपरत्वं प्रतीयेत। परन्तु तथा अन्वयस्तु नास्ति। अत्र तमुवाच हृषीकेश प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विशीतन्तम् इदं वचः इति तु पदैकवाक्यतापन्नम् एकं वाक्यम्, अशोच्यानन्वशोचस्त्वम् इति तु पदैकवाक्यतापन्नम् अपरं वाक्यम्। अत्र प्रहसन्निव इत्यस्य अंशस्य यत् अनयोः पदयोः उत्तरवाक्येन सह अन्वय एव नास्ति। तर्हि दशमश्लोके विद्यमानं यत् पदद्वयं तस्य पदद्वयस्य तस्मिन्नेव वाक्ये प्रयुक्तैः इतरैः पदैः खलु अन्वयः वर्तते, न तु तदुत्तरवाक्ये विद्यमानैः पदैः इति कृत्वा अत्र परिहासः नैव प्रतीयते। इति कृत्वा कथं भवता परिहासपरत्वम् उच्येत? तद् नैव वक्तुं शक्यते। तथा च अत्र अन्वयसामग्रीं विनापि भवता अत्र बलात् परिहासपरत्वं स्वीकर्तव्यम् आपतति इति कृत्वा नैव प्रतीयते अत्र परिहासपरत्वम् इति एकः दोषः तृतीयः। परन्तु तदुपरि अत्र ते एवं वदन्ति तथा न, अत्र परिहासपरत्वम् एवं रीत्या न प्रतीयेत चेदपि अत्र पदाध्याहारं कृत्वा अत्र सः अर्थः अत्र प्रतिपाद्यते इति वक्तुं शक्यते। कथम् इति चेत् इति शब्दः कश्चन अत्र अध्याहर्तव्यः अस्ति। तथा च इदानीम् एवम् अत्र योजनां कुर्मः। अध्याहारो नाम यदा कस्यचित् वाक्यस्य अर्थः निर्णीयते, निर्णीततात्पर्यकं यदा वाक्यं भवति, केनचित् कारणेन यदा तात्पर्यं निर्णीयते तदानीं तत्तात्पर्यनिर्वहाय यदा वाक्यार्थस्य परिपूर्णता वक्तव्या तदानीं तदर्थम् अविद्यमानमपि किञ्चित् पदं तत्र अस्ति इति कल्पनीयमस्ति। तर्हि तदा तत्र किञ्चित् पदकल्पनं यदा क्रियते तदानीं सः पदाध्याहारः इति उच्यते। तथा च प्रकृते इति शब्दः अत्र अध्याह्रियते चेत् मया अपेक्षितः अत्र परिहासपदार्थस्तु प्रतीयते। इदानीं तात्पर्यगमकं तु वर्तते खलु, यतोहि प्रहसन्निव इदं वचः उवाच इति दशमश्लोके वर्तते। तथा च अवश्यम् उत्तरस्य वाक्यस्य परिहासपरत्वम् अस्ति इति तात्पर्यवशात् वक्तव्यं। तथा च तादृशतात्पर्यं निर्वोढुं तादृशतात्पर्येण अपेक्षिते शाब्दबोधे जननीये पदाध्याहारे कर्तव्ये इति शब्दपदाध्याहारं कुर्मः। तथा च इवं योजनां कुर्मः। अशोच्यान् अन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासून् अगतासूंश्च नानुशोचन्ति पंडिताः इति प्रहसन्निव
तम् उवाच हृषीकेश इदं वचः सेनयोरुभयोर्मध्ये इदं वचः इत्येवं योजनां कुर्मः तथा च एवं योजनायां कृतायां सत्याम् अत्र प्रहसन्निव इत्यस्य अंशस्य उत्तरेण वाक्येन अन्वयः भवति इति शब्दाध्याहारे सति तथा च तस्य वाक्यस्य परिहासपरत्वम् अपि प्रतीयते इति कृत्वा अत्र परिहासपरत्वं सुतरां लभ्यते खलु इति प्रश्ने सति तत्र उच्यते न एवं तु वक्तुं न शक्यते तदानीम् इति शब्दाध्याहारकृतः दोषः भवता इति शब्दाध्याहारः कर्तव्यः भवति खलु मया तु इति शब्दाध्याहारं विनैव अत्र वाक्यार्थः निर्वोढुं शक्यते अध्याहारस्तु सम्भवति सति सः वारणीयः वर्तते तथा च प्रकृते मया पूर्वोक्तरीत्या अस्य शास्त्रपरत्वं उपदेशपरत्वम् उपदेशत्वम् अत्र वक्तुं शक्यते तथा वक्तुं शक्यते चेत् अध्याहारं विना मया यदि वक्तुं शक्यते तर्हि ममैव खलु पक्षः स्वीकर्तव्यः अस्ति बलात् अत्र इति शब्दाध्याहारं कृत्वा अत्र अन्वयः यदि सम्पाद्यते तर्हि गौरवं तु वर्तते इति कृत्वा गौरवं भवतः मते वर्तते मम पक्षे तु सः नास्ति इति कृत्वा सः एकः दोषः चतुर्थो भवति तदुपरि तावन्मात्रं न तदुपरि दोषः उच्यते अत्र गतासून् अगतासूंश्च इति यः अंशः वर्तते इदानीं सः अंशः सर्वांशेन भवताम् अनुसारेण परिहासं प्रतिपादनार्थं स्वीकृतं भवति सर्वांशेन सर्वस्यापि तात्पर्यस्य गतासून् अगतासूंश्च नानुशोचन्ति पण्डितः इति भागः किमर्थः परिहासपरः इति भवता वक्तव्यम् मया तु तस्य शास्त्रपरत्वं वक्तुं शक्यते तर्हि कस्यचित् भागस्य शास्त्रपरत्वे सम्भवति सति परिहासपरत्वं नैव वक्तव्यं तथा सति तद् व्यर्थमेव स्यात् यतोहि शास्त्रपरत्वं नैव भवितुमर्हति तथा च शास्त्रे अस्मिन् उपदेशरूपे यदि शास्त्रत्वं यदा वक्तुं शक्यते तर्हि तस्य परिहासपरत्वं स्वीकृत्य यः यत् कल्पनं वर्तते तत् व्यर्थं कल्पनं प्रकृते किञ्चित् प्रयोजनमेव नास्ति इति तदुत्तरम् एका युक्तिः आचार्यैः उक्ता तदुपरि अत्यन्तं प्रबला युक्तिः अपि अत्र आचार्यैः उक्ता अन्तिमा युक्तिः अनेन अत्र सः भागः अत्र समाप्यते अन्तिमा युक्तिः इयं वर्तते अत्र इव शब्दः वर्तते खलु अशोच्यान् अन्वशोचस्त्वं तमुवाच हृषीकेश प्रहसन्निव भारत इति इव शब्दः वर्तते इव शब्दवशात् अत्र इदं किम् अवगम्यते अत्र वस्तुतः परिहासः नैव विवक्षितः इति ज्ञायते तथा च प्रहसन्निव इत्युक्ते परिहासं कुर्वन्निव वस्तुतस्तु परिहासं तु न करोति भगवान् इत्येव खलु अर्थः प्रतीयते इति इव शब्दवशात् तथा च प्रकृते परिहासः नैव विवक्षितः इति ज्ञायते अस्य यद्यपि एतद्विषये अत्र रामरायकविना एतावदेव उक्तम् अत्र इव शब्दवशात् वस्तुतस्तु परिहासस्तु न प्रतीयते इत्यवगम्यते तथा च वस्तुतो न परिहासः इति यद्यपि अत्र एवम् उक्तं तथापि एतद्विचारात् प्राक् एवम् आचार्यैः उक्तमासीत् अत्र ईश्वरस्य भगवतः अस्मिन् सन्दर्भे परमकारुणिकस्य भगवतः अर्जुने परिहासः नैव भवितुमर्हति इति च उक्तम् ईषद्विवरणमिव कृतं पूर्वम् परन्तु तस्यापि आशयस्य विवरणम् ईषत् इतोपि विस्तरेण गूढार्थदीपिकायां मधुसूदनसरस्वतीन्द्रपादैः किञ्चित् विवृतमस्ति तदनुसारेण विवरणं करोमि इदं तु एतेषामपि सम्मतं स्यात् यतोहि सा युक्तिः यदि अनुसिन्धीयते चेदेव अत्र इदानीं भाष्यार्कप्रकाशे विद्यमानम् इदम् अपि वाक्यं सम्यक् समन्वयति इति कृत्वा अत्र गूढार्थदीपिकायाम् आचार्यैः किमुक्तम् अत्र परिहासः कीदृशसन्दर्भः वर्तते अर्जुनः अत्यन्तं दुःखितः सः इदानीं प्रकृते दुःखनिवृत्तिम् इच्छति तर्हि अत्यन्तं दुःखितस्य दुःखनिवृत्तिम् इच्छतः अर्जुनस्य कृते इदानीम् इदं वाक्यं वदति भगवान् इति स्थितिः वर्तते अस्मिन् सन्दर्भे भगवान् तु परिहासं नैव कुर्यात् यतोहि परिहासो नाम कः पदार्थः इति चेत् लज्जोत्पादनानुकूलः सः अनुचितार्थप्रकाशनेन लज्जोत्पादनानुकूलव्यापारः परिहासः इति उच्यते यदि कश्चन अनुचितं कर्म किञ्चित् करोति तदानीं पश्यतु भवता इदम् अनुचितं कर्म कृतमस्ति इति एतत् किञ्चित् वक्रयुक्त्या वा कयाचित् वक्ररीत्या वा अथवा कयाचित् रीत्या वा इदं यदि प्रदर्श्य यदि तस्मिन् लज्जां यदि उत्पादयति तर्हि तादृशलज्जोत्पादनाय प्रयुक्तं यत् तादृशं वाक्यम् अथवा अन्याद् वाक्यप्रयोगः यः वर्तते तादृशवाक्यप्रयोगः एव परिहासपदार्थः भवितुमर्हति
तथा च प्रकृते इदानीम् अर्जुनः यद्यपि अत्र अनुचितं तु आचरितवान् वर्तते, यतोहि अर्जुनः किं चिन्तयति, मम तु इदानीं सन्न्यासः एव धर्मः, युद्धं तु अधर्मः इति सः चिन्तयति। तर्हि इदानीं तत् उभयं एतादृश भ्रमवान् सः इदानीं सर्वम् अस्त्रादिकं परित्यज्य रथं युद्धं न करोमि इति रथे उपविशति। तर्हि इदं तु अनुचितमेव आचरितं, यतोहि धर्मात्मा भगवान् अवश्यम् इदं नैव अङ्गीकरोति, अतः अनुचितमेव आचरितवान् इति तु भगवान् जानात्येव। तथा च भगवतः प्रकृते किं तात्पर्यमस्ति, अत्र अर्जुनस्य यत् अनुचिताचरणम् इदं न युक्तं, यतोहि तस्य विवेकः नास्ति प्रकृते, तथा च तस्य विवेकज्ञानम् उत्पादनीयमस्ति। इत्युक्ते युद्धे धर्मत्वप्रमा, सन्न्यासे च सन्न्यासश्च तस्य अधर्मः इति प्रमा च उत्पादनीया अस्ति। मम क्षत्रियस्य सतः अर्जुनस्य युद्धं धर्मः, सन्न्यासः अधर्मः इति यद् विवेकज्ञानम्, इदं विवेकज्ञानम् उत्पादनीयमस्ति भगवता, तदर्थमेव इतः परम् उपदेशः कर्तव्यः। तर्हि अत्र विवेकोत्पत्त्यै अत्र भगवान् किं कर्तुम् इच्छति, भगवान् अनुचिताचरणं कर्तुम् इच्छति, इत्युक्ते अनुचिताचरणप्रकाशनं कर्तुम् इच्छति। त्वया अर्जुनेन इदं यत् कृतम्, इदानीं युद्धं न करोमि इति यः सङ्कल्पः, सः सङ्कल्पः न समीचीनः, इदं तु अनुचितं वर्तते इति अनुचितार्थप्रकाशनमात्रमेव भगवान् कर्तुम् इच्छति, न तु अनुचितार्थप्रकाशनेन लज्जोत्पादनानुकूलव्यापारः। यतोहि प्रकृते लज्जा नाम कीदृशी, लज्जा नाम तद् दुःखसाधनमेव पुनः भवति, तद् दुःखरूपं वा दुःखसाधनं वा भवति। तथा च पूर्वमेव महति दुःखे इदानीं प्रविष्टः यः अर्जुनः, तस्य दुःखान्तरं तु उत्पादयितुं भगवान् नैव चिन्तयेत्, यतोहि भगवान्स्तु परमकारुणिकः। कारुण्यं नाम किं, परदुःखप्रहाणे च, पर समवेत दुःखध्वंसं यः इच्छति सः खलु कारुणिकः। प्रकृते तु भवान् तु परमकारुणिकः। अस्तु, अधार्मिकस्य कस्यचित् भगवान् पापानुसारेण दुःखं जनयेत्, परन्तु अर्जुनस्तु एतावत्पर्यन्तं धर्मिष्ठः एव आसीत्, सः कृपालुश्च वर्तते, भगवत्कृपाविषयश्च वर्तते। तथा च भगवत्कृपाविषयस्य अर्जुनस्य पूर्वमेव महति दुःखे इदानीं प्रविष्टस्य अर्जुनस्य प्रकृते यदि लज्जारूपं दुःखान्तरं यदि जनयेत्, तर्हि प्रकृते तत् अननुकूलमेव स्यात् इति कृत्वा अत्र प्रकृते लज्जाम् उत्पादयितुं तु भगवतः इच्छा नास्ति, किन्तु अर्जुनस्य विवेकज्ञानम् उत्पादनीयम् इत्येव भगवतः इच्छा, इत्येव परमकारुणिकस्य भगवतः आशयो वक्तव्यः। तथा च प्रकृते अयं परिहासपदार्थः अनुचितार्थप्रकाशनेन लज्जोत्पादनानुकूलव्यापारः न, किन्तु अनुचितार्थप्रकाशन अनुकूलव्यापारमात्रम्। तथा च अत्र परिहासपदार्थस्य गौणः अर्थः एव स्वीकर्तव्यः। अनुचितार्थप्रकाशनानुकूलव्यापाररूपे गौणे अर्थे एव इदानीं प्रहसन्निव इति शब्दस्य अर्थः वक्तव्यः। तदर्थमेव इव शब्दः तात्पर्यग्राहको भवति। तथा च अनुचितम् अर्थं प्रकाशयति भवान् परिहासं तु नैव करोति इति कृत्वा प्रकृते परमकारुणिकस्य भगवतः अर्जुने अत्र परिहासभावः नैव उदेति इति कृत्वा अत्र परिहासार्थमेव इदं वाक्यम् इति यत् अन्यैः आचार्यैः उक्तं, सः पक्षः नैव स्वीकर्तुं शक्यते इति कृत्वा, तथा च इयं या युक्तिः सा तु विस्तरेण गूढार्थदीपिकायां वर्तते, परन्तु अस्याः एव युक्तेः संक्षेपेण कथनम् अत्र भाष्यार्कप्रकाशिकायाम् आचार्यैः कृतमस्ति अन्तिमयुक्तेः। तथा च एताभिः युक्तिभिः अस्माभिः इदं निश्चेतुं शक्यते यत् अत्र अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पण्डिताः इति वाक्यस्य केवलपरिहासपरत्वं नैव वक्तुं शक्यते। तथा च पूर्वोक्तरीत्या मोक्षरूपप्रयोजनप्रतिपादकत्वात् तत्प्रति ब्रह्मज्ञानस्य कार्यकारणभावस्य च अनेनैव श्लोकेन बोध्यमानत्वात् अयमेव श्लोकः अत्र शास्त्रोपक्रमः, तथा च अत्रैव शास्त्रारम्भः इत्येवम् अस्य अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासूंश्च नानुशोचन्ति पण्डिताः इत्यस्य श्लोकस्य शास्त्रान्तर्गतत्वम् अस्त्येव। तथा च भगवत्पादैः यदुक्तं यस्माच्च अस्मादेव श्लोकात् भाष्यं रचितम् इत्येतत् सर्वं साधु एव इति उक्त्वा अत्र मम वाक्यम् अत्र अहम् उपसंहरामि। श्रीगुरुभ्यो नमः। So I will try to summarize whatever that I had just presented in English. So basically what I had said was this. So the context is this.
the school of Advaita Vedanta has taken a position that even though the Bhagavad Gita is very famous as, which comprises as 18 adhyayas, according to the Shankara Bhashya and the further commentators and the Sampradaya, the Shastropadesha actually starts from the 11th verse of 2nd adhyaya, not before. Whatever portion that existed before the 11th shloka was only story, and there was no any kind of Shastropadesha, but only from the 11th adhyaya the Shastropadesha actually happens. This is a position that is taken by the school of Advaita Vedanta. To this extent, so this partially this is also acceptable to the Vishishtadvaita school also. The Vishishtadvaita school also agrees that up to the 10th shloka of the 2nd adhyaya, it is only the story. To prepare the context for the Shastropadesha. But what they agree is that the 11th shloka is also a part of the story itself. The Shastra only begins from the 12th shloka. So according to the position of Vishishtadvaita Vedanta, the 11th shloka, as agreed in the school of Advaita Vedanta, which is the Ashocyananga Shochastam, it does not belong to the Shastra. So the Upadesha does not happen there. This is their position. So in order to refute, which is very clear in their commentaries of Ramanujacharya and other commentaries. So in order to refute, in order to counter-argue this position, Ramaray Kavi has presented many arguments in his commentary of Bhashyarka Prakasham. I have summarized the arguments in Sanskrit, and I will again try to summarize it very shortly in English. So one logic that the commentator Ramaraya Kavi has presented was that, see, whatever that expounds something which is hitam to us should be considered as Shastra. Now in the 11th shloka, which is Ashocyananga Shochastam, the prayojana of the Shastra, which is the Ajnana Nivritti or the Moksha itself, is expounded. Not only that, the cause and effect relationship of the Moksha and the Brahmajnana is also expounded. So it is not possible to negate that there is nothing has expounded in this verse which is Hita is not an argument that can be presented because there is Hitopadesha. The Moksha is expounded and also its cause is also expounded. For that reason, the 11th shloka should be considered as the Shastra. This is the first logic. And the second logic was that whenever there is a Sarvanama Shabda, which is the pronoun, whenever there is a pronoun, now in the 10th verse, there is a pronoun called Idam Vacha. Now, according to the position of Vishishtadvaita, the Idam Shabda, the pronoun expounds, it refers to the 12th verse, not to the 11th verse, because 11th verse is not a Shastra according to them. So, technically that Idam Shabda should refer to the 12th verse. So, in between the verse which lies is not referred by the Idam Shabda. So, this is their position. Now, this is not agreeable to us because whenever a pronoun is used in a sentence, then effectively there is a general rule that we accept, which is that a pronoun should refer another meaning which is verbally stated, which is near to the pronoun. So when something is very far from the pronoun, that entity should not be referred by a pronoun. This is a general rule with exceptions. Whenever there is some strong reason not to accept this general rule, we do not agree this rule. But however, if there is no any strong reason not to apply this rule, we should not obstruct this rule. This is the position that is taken by all the Shastrakaras. So in the doctrine of Advaita Vedanta, now based on the interpretation that we give you, now it is possible to secure this law. So because now according to us, the 11th shloka is also Shastra. So in the 10th shloka, the pronoun can refer to the very subsequent shloka itself, which is the 11th shloka. But in the interpretation, based on the interpretation given by the scholars of Vishishtadvaita, we have to agree that now it only refers to the 12th shloka, not the 11th. So now you are giving an exception to this rule without any strong reasons. So this is not a good position. This is the second logic. And the third reason is that, see, there is no literal connection between the word the Prahasan and the 12th verse. Because Prahasan word is a part of the 10th verse, which cannot be connected to the 11th verse. Therefore, we cannot say that
the word, the subsequent, the 12th verse is actually to do the parihasa of Arjuna, because the word prahasam is not connected with that verse at all. So to that, they counter argue that, see, it is by supplying a word iti, we can get the required relation between the words. Now, supplying of a word or which is referred to as adhyahara otherwise in Shastra. So it is when so this technique is used whenever the intention of a word is known, and in order to serve that intent, we may have to supply a word which is not in the statement itself. This is called the adhyahara. So by doing the adhyahara of iti shabda, now we can get the appropriate connection between the verbal references, and we can make this conclusion. This was their argument, but what we said to that is that, see, you can supply the word unless and until it is very much required. Now we are able to interpret this without supplying a word itself. So now you have a gaurava. In Paksha we have the laghava. The technique that we applied is more laghu bhuta. So your position is not correct. This was the other argument, and the other argument was that it is not possible to have a the parihasa bhava of Bhagavan upon the Arjuna, because see, parihasa, what is a parihasa? The parihasa is an action that we do with an intention to create a sense of shame or shyness to another person when he does something which is not right or improper. But the sense of shame or shyness or embarrassment itself is not something that we desire for. It is a dukkha sadhana. It is always a cause of sorrow. No one would like to get embarrassed in front of someone. So the Bhagavan already know that the Arjuna is already suffering a lot, and hence he wouldn't want to make it more worse by creating a sense of embarrassment to the Arjuna, especially to the Arjuna and especially in front of everyone. So the intention of the statement made by the Arjuna cannot be for parihasa, because the lakshana of parihasa is that anuchitartha prakashanena lajjotpadananukula vyapara. It cannot be the case because he cannot create. It is not proper to create a sense of shyness to Arjuna, because it will make everything worse. So his only intention is that to show what is done by the Arjuna, which is anuchita. So now what the anuchita which is done by the Arjuna is that, now he thinks that the yuddha is adharma and the sannyasa is as dharma. So this is a wrong notion that the Arjuna has. Now Bhagavan should remove this wrong notion, because he is the embodiment of the dharma itself. So the Bhagavan should give an upadesha to Arjuna, see, this is your position, this is anuchita. So only what the Bhagavan intends to do is anuchitartha prakashanam, which means to illustrate, to expound that this is what is anuchita. You have this notions, these are wrong. This is anuchita. Not to create a shyness, because it does not help in any way. The only thing that Bhagavan needs to do is to create his action to his dharma. For that, he needs to have the viveka jnana, and for the viveka jnana, he is presenting that what is wrongly done by the Arjuna. So this is the only intention that the Bhagavan has, not to create a sense of shyness to the Arjuna. So of course, if that cannot be the intent of the Bhagavan, then you cannot interpret the 11th verse in that way how you have interpreted. So it should be that Upadesha should only to create a Viveka Jnana to the Arjuna. Hence, it should be considered as a Shastra itself, not a Parihasa Vakya. Therefore, the Ashocyanam Vashocastam Prajnavadanscha Bhashase is a verse which is Shastra itself, not just a Parihasa Vakya. This has been the arguments and the conclusions as presented by the Ramaraya Kavi in the Bhasharka Prakash. And thank you, Nitinji, for giving this platform to present this topic. Thank you. Thank you very much, Karthik ji, for presenting on a very interesting topic. I think, except for students of Vedanta, Bhagavad Gita is something which is popularly available, studied by many people at large, even those who are not students of Vedanta. So they would not be aware of these technical discussions about where the Gita Shastra begins and all this. So it is a very fascinating discussion. Thank you for highlighting the same. Thank you very much.